कैलासशिखरे रम्ये देवदेवं जगद्गुरुं प्रपच्छ पार्वतीकान्तं शङ्करं लोकनायकम्। पार्वत्युवाच देवदेव महादेव सर्वज्ञ सुखदायक आपद्दुःख दरिद्रादि पीडितान् नृणां विभो। यद्वितं सुखसम्पत्ति धनधान्यकरं सदा विशेषतो राजकूले शान्तिपुष्टिप्रदायकं बालग्रहादिशमनं नानासिद्धिकरं नृणां नोक्तपूर्वं च यन्नाथ ध्यानपूजा समन्वितं वक्तुमर्हस्य शेषेण ममानन्दकरं परम्। ईश्वर उवाच स्तवराजं महामन्त्रं भैरवस्य शृणु प्रिये सर्वकामार्थदं देवी राज्यभोगप्रदं नृणां स्मरणात् स्तवराजस्य भूतप्रेतपिशाचकः विद्रवन्त्यभितो भीतः कालरुद्रादिवप्रजः एकतः पन्नकः सर्वे गरुडश्चैकतस्तथा एकतो घनसङ्घाताश्चण्डवातो यथैकतः एकतः पर्वताः सर्वे दम्भोलिस्त्वैकतस्तथा एकतो दैत्यसङ्घाता यकतः स्यात् सुदर्शनम् एकतः काष्ठसङ्घाता एकतोऽग्निकणो यथा घनान्धकारस्त्वेकत्र तपनस्त्वेकतस्तथा तथैवास्य प्रभावस्तु स्मृतमात्रेण दृश्यते। स्तवराजं।